विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयीषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः इति भगवत्पादैः भगवान् सुब्रह्मण्यः प्रार्थितः। तादृशस्य सुब्रह्मण्यस्य भगवतः दर्शनार्थं तिरुचेन्दूर् क्षेत्रं वयम् आगतवन्तः स्मः। तत्र भगवतः दर्शनम् इतः परमेव कर्तव्यं। कथं कृतं, भगवान् कीदृशः आसीत् इति अचिरादेव निवेदयिष्यामि अग्रिमचलच्चित्रमुद्रणे। समीचीनं दर्शनं सम्पन्नं। तत्र तिरुचेन्दूर् क्षेत्रे एव सूरपद्मस्य तारकासुरस्य च संहारः सुब्रह्मण्यस्वामिना कृतः इति प्रसिद्धिः वर्तते। अस्मिन्नेव क्षेत्रे ललितानवरत्नमाला इति तमिळ् ग्रन्थः अगस्त्यमुनिना स्कन्दस्य कृते उपदिष्टः इति प्रसिद्धिः वर्तते। अतः भगवत्पादकृत सुब्रह्मण्यभुजङ्गस्य एवं ललितानवरत्नमाला इति तमिळ् स्तोत्रपाठस्य च पारायणम् अस्माभिः कृत्वा अनन्तरं स्वर्णरथे भगवान् स्कन्दः कार्तिकेयः दृष्टः। एवं रीत्या इतरपरिवारदेवतानां दर्शनं च समाप्य वयं बहिरागताः। नमस्काराः।